ॐ श्री परमात्मने नमः। अथ श्रीमन्नारायणीयम् षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च। दक्षो विरिञ्जतनयोऽथ मनोस्तनूजां लब्ध्वा प्रसूतिमिग षोडश चापकन्याः धर्मे त्रयोदश ददौ पितृसुष्वतां च स्वाहां हविर्भुजि सती गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी सुषवे भवन्तं नारायणं नरसखं महितानुभावं यज्जन्मनि प्रमुदिता स्थितदूर्यघोषाः पुष्पोत्करान् प्रववृषूर्नुनुवुर्सुरौघाः दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलव्यै पर्याय निर्मित तमः समरौ भवन्तौ शिष्टैककङ्कटममुन्यहतां शलीलम् अन्वाचरन्नुपदिशन् नुपदिशन्नभिमोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रम मध्यवासीः शक्रोधते शमदपो बलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघायमारं कामो वसन्तमलयानिलबन्धुशाली कान्ता कटाक्षविशिकै विकसत्विलासैः विध्यन्मुहुर्मुकुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयाथ जगते मृदुहासभाजा भीत्यालमङ्गज वसन्त सुराङ्गनावह मन्मानसन्त्विगजुषत्वमिति ब्रुवाणः तो विस्मयेन परितस्त्वददामतैषां प्रादर्शय स्वपरिचारककातराक्षीः सम्मोहनाय मिलिता मदनाधयस्ते त्वद्दासिका परिमलयु किल मोहमापुः तत्तान् त्वया च जगुर्हुस्त्रयैव त्रपयैव सर्वासि कर्म गर्वसमनीं पुनरूर्वसिन्तां दृष्टोर्वशिं तव गतां च निशम्य शक्रः पर्याकुलो जनि भवन् महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव दक्षस्तु धातुरतिरालनया रजोऽन्तः नाद्यादृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धस भवत्तनुमेव सर्वं यज्ञे च वैरपिशुने स्वसुधाव्यमानी क्रुद्धे समर्थितमकस्सतु कृतसीर्तः देवप्रसादितहराधतलब्धजीवः त्वत्पूरितकृतुवरः पुनरापशान्तिं सत्त्वं प्रशान्तिकर पाहि मरुत्पुरेश। इति श्रीमन्नारायणीये नरनारायणावतारवर्णनं दक्षयागवर्णनं चेति षोडशं दशकं समाप्तं। नारायणाखिल गुरु भगवन् नमस्ते। नारायणाखिल गुरु भगवन् नमस्ते। अथ शब्ददशं दशकं ध्रुवचरितवर्णनम्। उत्तानपाद नृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्यासु नीतिरिति बर्धुरनाधृता सा त्वामेव नित्यमगतिः शरणं गता भूत्। अङ्खे पितुः सुरुचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽतिरोक्ष्यन् आक्षिक्षिपे किल शिशुसुतरां सुरुच्या दुस्सन्ध्यजा खलु भवद्विमुखैरसूया। त्वन्मोहिते पितरि पश्यति दारवश्ये दूरन् दुरत्तिनिहतः स गतो निजाम्बां सापि स्वकर्म गतिसन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस। आकर्ण्यशोऽपि भवतर्चन निश्चितात्मा मानी निरेत्य नहरात् किल पञ्चवर्षः सन्तृष्ट नारद निवेदित मन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्ण हृदयेन हरिङ्गतेन श्रीनारदेन परिशान्त्विद चित्तवृत्तौ बालस्त्वतदर्पित मना क्रमवर्धितेन नित्ये कठोर तपसा किल पञ्चमाशान् तावत् तपोबल निरुच्छ्वसिते दिहन्ते देवार्थितस्त्वमुदयत् करुणाद्रचेताः त्वद्रूपचित्र चित्रसनिलीन मथे पुरस्तात् आविर्बभूवित विभो गरुडाधिरूढः। त्वद्दर्शन प्रमद भारतरङ्गितन्तं दृग्भ्यां निमग्नमिव रूपरसायनेति तुष्टूषमाणमवगम्य कपोलदेशे सम्पृष्टवानसि धरेण तथाधरेण तावद् विभोद विमलं प्रणुवन्तमेनम् आभाषतास्त्वमवगम्य तदीय भावं राज्यं चिरं समनुभूय भजस्य भूयः सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम् इत्युच्छिषि त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिल जनो नगरीमुपेदः रेमे चिरं भवदनुग्रह पूर्णकामः ताते गते च वनमादृतराज्यभारः। यक्षेण देव निहते पुनरुद्धमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुक्त्या शान्त्या प्रसन्न हृदया तद्धनदातुपेतात् त्वद्भक्तिमेव सदृढां वृणोन्महात्मा अन्ते भवत्पुरुषनीत विमानयाथः मात्रा समन् ध्रुवपते मुदितोऽयमास्ते। एवं स्वभृत्य जनपालन लोलद्धिस्त्वं वातालयाधिपनिरिन्दि ममामयोघान्। इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तं। नारायणाखिल गुरु भगवन् नमस्ते। नारायणाखिल गुरु भगवन् नमस्ते। अथ अष्टादशं दशकं पृथुचरितवर्णनम्। जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्कस्य व्यजनिसुतस्य वेननामा तद्दोषो व्यतितमतिः स राजवर्यः त्वत्पादे निहितमनावनङ्गतोऽभूत्। पापोऽभिक्षितितलपालनाय वेनः पौराध्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजफलमेव सम्प्रशंसन् भूचक्रे तव यजनान्यरौत्सीत्। सम्प्राते हितकथनाय तापसौघे मद्धोऽन्यो भुवनपतिर्न कश्चनेति। त्वन्निन्दावचन परो मुनीश्वरैस्तैः शापाग्नौ शलभत शामनायिवेनः तन्नाशात् कलधन भीरुकै मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथिता ततोरुदण्डातोर्दण्डे परिमथिते त्वमाविरासीः। विख्यातः पृथुरिति तापसोपतिष्ठैः शूधात्यः परिणुत भावि भूरि वीर्यः वेनार्थ्या कपलित सम्पदं धरित्रीम् आक्रान्ता निज धनुषा समामकार्षीः भूयस्ता निज कुल मुख्य वत्सयुक्तैः देवाध्यै समुचित चारु भाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनु मधुदुहस्त्वम् आत्मानै यजति मगैस्त्वयि धृतामन् आरब्धे सततमवाजि मेधयागे स्पर्धालु शतमकयेत्य नीचवेषः हृत्वा स्वन्तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुर्ति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मधुरिपुमैक्षता स्वयं स्वं तद्दत्तौ वरमुपलभ्यं भक्तिमेकां कङ्गान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्ठासनकमुखान् मुनीन् पुरस्तात् विज्ञानं नैकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्दसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वादगेगवासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम अष्टादशं दशकं समाप्तम्। नारायणाखिल गुरु भगवन् नमस्ते। नारायणाखिल गुरु भगवन् नमस्ते। अथ एकोनविंशं दशकं प्राचेतशकथानुवर्णनम्। पृथोस्तु नप्ता पृथुधर्मकर्मठः प्राचीनबर्हिर्युवतौ प्रचेतसो नाम सुचेतसुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुः शुश्रूषा निरतस्य शासनात् भवत्तपस्याभिरता दशापिते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरम् तथा भवन्तीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरप्रचेसताम् उपादिशत् भक्ततमस्तव जलान्तरे भवन्तमासे विशदायुधं समाह भव सुखास्वादरसादमीष्व्यान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषा मतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां हृदयातनारद प्रदर्शितात्मा भवतात्मताययौ कृपाबलेनैव पुरप्रचेतसां प्रकाशमाहापदकेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्जितयुधिः प्रचेतसां तावदया च तामपि। त्वमेव कारुण्यभरात् वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवद्वसौ रुधिरनुतिश्च कामदा अवाप्य कान्तां तनया महीरुहा तया रमध्वं दशलक्षवत्सरीं स्तुतोऽस्तु दक्षो ननु दक्षनाक्षमां प्रयास्यतेतीन्यगतो मुदैवतान् ततश्च ते भूतलरोधिनस्तरुन् क्रुद्धो दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तान् तनयामवाप्यतां त्वदुक्तकालं सुखिनोऽभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेदसो नारदलब्धया धिया अवापुरानन्दपदं तथाविधः त्वमेष वातालयनाथ पाहि माम्। इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम एकोनविंशं दशकं समाप्तम्। नारायणाखिल गुरु भगवन् नमस्ते। नारायणाखिल गुरु भगवन् नमस्ते।